एकाकिना तपोद्वाभ्यां पठनं गायनं त्रिभिः चतुर्भिर्गमनं क्षेत्रं पंचभिर्बहुभिः रणम्। अयि तपः साधयन्तः संस्कृतं पठन्तः गायन्तः मित्रैः कुटुम्बीजनैः च सह वार्तावलीम् अवलोकयन्तः प्रियाः प्रेक्षकाः। वार्तावलीति कार्यक्रमस्य नवीने अंके तत्र भवतां समेषामपि नमः पूर्वकं स्वागतं करोमि। एषः अहं गवीशद्विवेदी। सहैव प्रवाचनदायित्वं निभालयन् नमो भावपुरस्सरम् अहं नारायणदत्तमिश्रः अपि अभिवादये सर्वान् प्रियवीक्षकान्। एकाकी यतचित्तात्मा निराशीरपरिग्रहः किं वा एकान्ते सुखमास्यतां प्रभृतयः उक्तयः तु श्रुताः एव स्युः अस्माभिः सर्वैः अपि। नूनमेव शास्त्रवचनानि एतानि, अतः एतेषाम् अनुसरणमपि सश्रद्धम् अनारतं च कुर्मः वयम्। लोके अपि तथैव अस्ति दृश्यमानं। मनुजेन एकाकिना एव साधनीयं भवति सर्वं। जीवनस्य एताम् एव शिक्षाम् आप्नुमः एतदङ्कीयेन सुभाषितेन एतेन। एकाकी चिन्तयेन्नित्यं विविक्ते हितमात्मनः एकाकी चिन्तमानो हि परम श्रेयोऽधिगच्छति। मनुष्य को एकांत में ही अपने हित का नित्य चिंतन मनन करना चाहिए, क्योंकि एकांत में विवेक पूर्वक चिंतन करने वाले को ही परम श्रेय प्राप्त होता है। A person should think about his welfare every day in solitude, because only the one who thinks wisely in solitude achieves the ultimate benefit. सत्यमेव विवेक संयुतं चिन्तनं विधातुं ज्ञान विज्ञानमयं सर्वम् अधिगन्तुं च अनिवार्यतया एकान्तः आश्रयणीयः। एकान्तः शान्तभावः च आश्रयणीयः भाषाभ्यासार्थमपि, यतः प्रवाहमयस्वरेण संस्कृतश्रवणम् एकाग्रताम् अपेक्षते। कार्यक्रमे अत्र तावत् प्रस्तुमः समेषां ज्ञानवर्धनाय संस्मारणाय च विगतसप्ताहे घटिताः विविधाः प्रमुखवार्ताः प्रवाहिवार्ता माध्यमेन। प्रधानमन्त्रिणा नरेन्द्रमोदिनः प्रसिद्धः लोकप्रियः च मन की बात इति कार्यक्रमः जनवरी मासस्य 19 दिनाङ्के प्रसारितः स्यात्। प्रायशः कार्यक्रमः एषः प्रतिमासम् अन्तिमे रविवासरे एव प्रसार्यते, परम् एतस्मिन् क्रमे ततः पूर्वमेव एतस्य प्रसारणं जायेत। नवदिल्ल्याम् ऐषमः भारत मोबिलिटी ग्लोबल एक्सपो इत्यस्य वाहनोद्योगपरस्य प्रदर्शनकार्यक्रमस्य शुभारम्भः जातः। प्रधानमन्त्री मोदी अत्र न्यरूपयत् यत् देशे मध्यमवर्गस्य प्रवर्धितेन सहभागेन नगरीकरणेन अथ च निर्माणमधिभारतम् इत्येतस्याः नीतेः साहाय्येन वाहनोद्योगः प्रवर्धते इति। प्रधानमन्त्रिणा नरेन्द्रमोदिनः अध्यक्षतायां सम्पन्ने केन्द्रीय मन्त्रिमण्डलीयोपवेशने महत्त्वपूर्ण निर्णयद्वयं स्वीकृतं गतं, यत्र श्रीहरिकोटा प्रक्षेप्यास्त्र केन्द्रे प्रायः 400 कोटि रूप्यकैः तृतीय प्रक्षेप्यास्त्र संरचनापरस्य मञ्चस्य निर्माणम् अथ च केन्द्रप्रशासनस्य कर्मचारिभ्यः 8 वेतनायोगानुशंसनम् अन्तर्हितम्। गतवर्षमुपलक्ष्य राष्ट्रपतिना राष्ट्रीय खेल पुरस्काराः प्रदत्ताः। ऐषमः 4 क्रीडकाः देशस्य सर्वोच्च खेल सम्मानेन मेजर ध्यानचन्द खेलरत्न पुरस्कारेण सभाजिताः। 34 संख्याकाः क्रीडकाः तावत् अर्जुन सम्मानेन, 5 प्रशिक्षकाः च द्रोणाचार्य पुरस्कारेण अलङ्कृताः। भारतीयान्तरिक्षानुसन्धान संघटनेन तावत् पुनरपि ऐतिहासिकः पदक्षेपः विहितः। संघटनस्य एतस्य स्पैडेक्स मिशन इत्येतेन अन्तरिक्षयानद्वयगतं संयोजनं वियोजनं च अधिकृत्य ऐतिहासिकं विशेषसाफल्यमधिगतम्। इस्राएल देशस्य मन्त्रिमण्डलेन सर्वथा स्वीकृतः गाजा संघर्षविरामसन्धिः। 33 संख्याकाः बन्धकाः तावत् भवेयुः प्रथमचरणे विमुक्ताः। संघर्षविरामावधिकः सन्धिः तावत् जनवरी मासस्य 29 दिनाङ्कात् भवेत् अनुपालितः। मकर संक्रान्तेः शुभावसरे प्रयागराजीये महाकुम्भे प्रथमम् अमृतस्नानं भव्यतया सम्पन्नम्। महाकुम्भ सम्बद्धस्य प्रथमामृतस्नानादिकस्य भव्यं दिव्यं च दृश्यम् इतोपि रम्यं विधातुम् उत्तरप्रदेशस्य मुख्यमन्त्री उदग्रयानैः भक्तेषु पुष्पवृष्टिमपि तत्र कारितवान्। प्रवाहमयस्वरेण वार्ताः अभिज्ञाय साम्प्रतं क्रमः अस्ति केन्द्रजप्रभागीयायाः
वृत्तप्रस्तुतेः। एतस्मिन् च अभिनवे अङ्के वृत्तमस्ति अभियानविशेषद्योतकम्। यतः भारतप्रशासनं सर्वदैव भारतस्य भव्यताम् अभिवर्धयितुं भवति सन्नद्धम्। एतस्मिन् क्रमे ऋतुविज्ञानदिशि नूतनं विशेषाभियानं प्रवर्तितमस्ति। किमस्ति अस्य वैशिष्ट्यम् अथ ऋतुविज्ञानविषये किं च अस्ति शास्त्रकथनम् इति अवलोकयामः एतेन वृत्तमाध्यमेन। ऋतुपरम्परा तु सृष्टेः आरम्भकालतः एव मानवैः अस्ति ज्ञायमाना। तत्रापि विशेषरूपेण भारते ऋतुविज्ञानमस्ति वर्णितं विविधेषु ग्रन्थेषु। भारतीय ऋतुविज्ञानं केवलं ऋतूनाम् अध्ययनम् एव न, अपि तु अस्माकं संस्कृतेः, परम्पराणां, जीवनचर्यायाः च अङ्गभूतम् अस्ति। ऋतुज्ञानं विज्ञापयति यत् प्रकृत्या सह सामञ्जस्यं नितराम् अनिवार्यमस्ति, तदा एव अस्मज्जीवनं सन्तुलितं समृद्धं च स्यात्। अनतिचिरमेव भारतीय ऋतुविज्ञानविभागस्य सार्धैकशततमः स्थापनादिवसः आचरितः। एतस्मिन् विशिष्टे अवसरे प्रधानमन्त्री नरेन्द्रमोदी मिशन् मौसम इत्यस्य किं वा ऋतुविज्ञानाभियानस्य प्रवर्तनं कृतवान्। ऋतुविज्ञानदृष्ट्या सर्वथा सज्जं जलवायुस्तरादिकं च समुन्नतं विधातुम् एतस्य अभियानस्य उद्देश्यमस्ति। ऋतुविज्ञानक्षेत्रस्य समग्रनिरीक्षणार्थम् अत्याधुनिकप्रविधीनां समुन्नतप्रणालीनां च सविकासम् उच्चस्तरीयक्षमताप्रापणमपि अत्रैव अन्तर्भूतं भवति। इहैव ऋतुविज्ञानगता पूर्वसूचना, तत्सम्बद्धा समुचिता व्यवस्था, जलवायुपरिवर्तननिवारणयोजनाः च सम्मिलिताः सन्ति। प्रधानमन्त्री नरेन्द्रमोदी तावद् अत्र उक्तवान्, प्राकृतिकापदानां दुष्प्रभावं न्यूनीकर्तुम् अस्माभिः ऋतुविज्ञानविभागस्य अधिकतमकार्यक्षमताप्राप्तिः सर्वथा आवश्यकी अस्ति इति। प्रधानमन्त्री नरेन्द्रमोदी एतस्मिन् अवसरे भारतीयां ऋषिपरम्परां संस्मरन् उक्तवान् यदस्माकं देशे ऋषिभिः ऋतुविज्ञानविषये प्रभूतम् अनुसन्धानं कृतम्। हमारे ऋषियों ने ग्रहों की स्थितियों को समझा। हमने राशियों, नक्षत्रों और मौसम से जुड़ी गणनाएं की। कृषि पराशर ऋषि और बृहद संहिता जैसे ग्रंथों में बादलों के निर्माण और उनके प्रकार तक उस पर गहरा अध्ययन मिलता है। कृषि पराशर में कहा गया है, अतिवातम च निर्वातम, अति उष्णम चाति शीतलम, अत्यभ्रंच निर्भ्रंच षड्विधम मेघ लक्षणम। अर्थात हायर और लोअर एटमॉस्फेरिक प्रेशर, हायर और लोअर टेम्परेचर, इनसे बादलों के लक्षण और वर्षा प्रभावित होती है। आप कल्पना कर सकते हैं, सैकड़ों हजारों वर्ष पूर्व बिना आधुनिक मशीनरी के उन ऋषियों ने, उन विद्वानों ने कितना शोध किया होगा। प्रधानमंत्री समुचित जलवायुस्तरयोः अथ जलवायु परिवर्तनस्य च मिथः समग्रानुकूलोद्देश्येन अन्वितम् IMD विजन 2047 इत्येतं विवरणविशेषम् अपि प्रकाशितवान्। एकं स्मारकनाणकम् अथ प्रैषचिटिकाम् अपि प्रवर्तितवान्। प्रधानमन्त्री एतस्मिन् अवसरे भारतमण्डपम् इत्यत्र आयोजितां प्रदर्शनीम् अपि अवलोकितवान्। गवीषद्विवेदीकृतं वार्तावलीवृत्तं DD न्यूज़। शोभनम् ऋतुविज्ञानं वा स्यात् विज्ञानान्तरं वा, साधारं किं वा संस्कृतपरं ज्ञानं तु संस्कृतमेव श्रवणार्थं समुचितम् इति प्रतिभाति मे। सत्यं,
दर्शकाः, अत एव विज्ञानविषयं संस्कृतज्ञानेन संस्कृतया च भाषया सह चर्चितुं त्रिज्याप्रभागान्तरवर्तिनि साक्षात्कारक्रमे साधितसम्पर्कः अस्ति डॉक्टर सचिन कठाले वर्यः। पश्यामः संवादविशेषम् एतम्। नमोस्तु सकलेभ्यः संस्कृतानुरागिभ्यः दर्शकेभ्यः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः संस्कृतानुरागी, यः सम्भाषणसन्देश नाम पत्रिकायाः सह सम्पादकः अस्ति। अथ असौ भारतीयज्ञानपरम्परायाः अपि विशिष्टः कश्चन प्रसारकः। तावत् अहं डॉक्टर सचिन कठाले वर्यस्य स्वागतं करोमि वार्तावल्याः साक्षात्कारक्रमे। महोदय, मम प्रथमः प्रश्नः यत् भवान् बोटनी इन अथर्ववेद अथ MSc इति तावत् तत्र PhD अपि भवान् कृतवान्, अथ MSc इति उपाधिः अपि भवता गृहीतः अस्ति। कथमिव संस्कृतेन सह सम्बन्धः जातः भवतः? उत्तमः प्रश्नः। वस्तुतः अहं तु वनस्पतिशास्त्रस्य बोटनी इत्यस्यैव छात्रः। तस्मिन् काले पैशन इति यः शब्दः उच्यते तथा वनस्पतिशास्त्रं मम अत्यन्तं प्रियः विषयः आसीत्। स इदानीमपि अस्ति, किन्तु यदा अहं BSc अन्तिमवर्षे पठन् आसम् तदा कस्यचित् संस्कृतवर्गस्य सूचना लब्धा। तत्र मया गतं मित्रैः सह सम्भाषणं पाठयितुं कश्चन वर्गः सः आसीत्। तस्मिन् वर्गे यदा अहं भागं गृहीतवान् तदा सम्भाषणस्य आरम्भः जातः। सा मम कृते नूतना काचित् भाषा या भासमाना आसीत्, तस्यां लघु वक्तुं शक्यते प्रगतिः काचित् अभवत्। तदा कस्मिंश्चित् कार्यक्रमे आयोजकैः अहं सूचितः यत् भवान् तु वनस्पतिशास्त्रस्य छात्रः अस्ति, अतः भारतीयवनस्पतिशास्त्रं मनसि निधाय भवान् किमपि प्रस्तौतु। अस्तु। तत् श्रुतवतः मम तु लघु हृदयाघातः जातः। यतोहि पाठ्यक्रमादिषु यद्यद्वा पठितं तत्र भारतीय न कुत्रापि भारतीयता कुत्रापि न आसीत्। उदाहरणम् एकं तत्रत्यः विषयः आसीत् वर्गीकरणं, क्लासिफिकेशन् आफ् प्लांट्स्। तत्तु BSc MSc इत्यादि कक्षासु यत् पठितमासीत् कस्यचित् वैदेशिकस्य नाम एव आसीत्, किन्तु आश्चर्यस्य समुद्रः नाम ऋग्वेदे यः विश्वस्य प्रप्रथमः ग्रन्थः इति उच्यते, ऋग्वेदे वनस्पतीनां वर्गीकरणम् अस्ति, अथर्ववेदे अस्ति, पुराणेषु अस्ति, किन्तु कस्मिंश्चिदपि पाठ्यक्रमे तद् न पाठितम्। अतः महान्तं खेदम् अनुभूतवान्। संस्कृतविषये यः महान् आदरः आसीत्, सः आदरः सहजतया संस्कृतं प्रति गतः इति अहं वक्तुं शक्नोमि। स्मरामि, अहं तत् परिवर्तनं स्मरामि। इदानीं 2520 अहं संस्कृतभारत्याः पूर्णकालिककार्यकर्तृरूपेण कार्यम् आरब्धवान्। तदनन्तरम् इदानीं प्रायः 8 वर्षाणि जातानि स्युः, अहं मम शोधकार्यं पूर्णं कृतवान्, तदपि ज्येष्ठानां मार्गदर्शनेन। विषयः तु आसीत् यथा भवता पूर्वमेव उल्लिखितम्, अथर्ववेदे वनस्पतिविज्ञानं। सत्यं। स च विषयः विशिष्टः एतदर्थमस्ति, डिपार्ट्मेंट ऑफ बॉटनी मध्ये वनस्पतिशास्त्रविभागे किन्तु संस्कृतलिप्या संस्कृतभाषया लिखितः सः मम ज्ञानानुगुणं भारतस्य प्रप्रथमः प्रबन्धः। स्वाभाविकतया विश्वस्यापि प्रथमः प्रबन्धः स्यात्। तत्रत्या भाषा कीदृशी इति भगवान् जानीयात्, किन्तु संस्कृतेन लिखितः वनस्पतिशास्त्रसम्बद्धः सः प्रथमः प्रबन्धः इति आसीत्। कुतश्चित् प्रकाशितः अपि तत्र एषः प्रकाशितः न जातः। प्रकाशनस्य विषये मया नैर्भर्यं न दर्शितं। कदाचित् अग्रे पश्येम, यतोहि कार्यस्य बाहुल्यमस्ति। किन्तु तदा यः BSc अन्तिमवर्षतः यः संस्कृतप्रवासः आरब्धः, सः एव प्रवासः इदानीमपि अनुवर्तते। गच्छता कालेन सङ्घटने विभिन्नानि दायित्वानि निर्वहन् यदा सम्भाषणसन्देशस्य सहसम्पादकरूपेण नियुक्तः तदा एव पत्रिकया सह मम सम्बन्धः जातः। ततः पूर्वम् अहं केवलं ग्राहकः प्रचारकः वा आसम्।
एवं महोदय, एषु दिवसेषु तत्र भारतीयज्ञानपरम्परायाः तत्र सर्वत्र प्रसारः तत्र दरीदृश्यते। अहं ज्ञातुकामः यत् भवता शोधः कृतः एतस्मिन् विषये, वनस्पतिशास्त्रं तत्र कथमिव लभ्यमानं भवति अथर्ववेदे इति। तर्हि नाम एतस्य शोधकर्मणः तत्र किमपि औचित्यं, विशेषौचित्यं भवान् तत्र प्रदर्शयति नाम बहुत्र इदानीं तु अवसरः एव अस्ति। निश्चयेन अहं यदा यदा अवसरः लब्धः तदा तदा तान् विषयान् तत्र वदामि अवश्यं। यतः मया क्लासिफिकेशन् इति विषयः उक्तं सः एक एव विषयः महात् आश्चर्यं जनयति। तदतिरिच्य अपि प्रत्यक्षं बॉटनी इति न स्यात्, किन्तु अथर्ववेदे मया उपशतानां वनस्पतीनां नामानि प्राप्तानि। तच्च बहूनि सूक्तानि वनस्पतिनाम्ना एव सन्ति। तावद् महत्त्वं तस्मिन् काले वनस्पतिशास्त्रस्य आसीत् इति वयं तदा ग्रहीतुं शक्नुमः। तदतिरिच्य शोभायाः वर्धनार्थं वनस्पतीनाम् उपयोगः, रोगनिवारणार्थं वनस्पति उपयोगः, शत्रुभ्यः रक्षणार्थं वनस्पति उपयोगः इत्यादयः विषयाः तत्र सन्ति। तत्र सूक्ष्मं संशोधनं न कृतं, किन्तु कर्तुं शक्यते। अनन्तरं विभिन्नाः प्रकाराः वनस्पतीनां तेपि तत्र दत्ताः, नाम क्लासिफिकेशन् भिन्नं, तदतिरिच्यापि विभिन्नाः प्रकाराः दत्ताः सन्ति। ग्राफ्टिंग, एकस्य सस्यस्य अपरसस्येन योजनेन यत् तृतीयसस्यं लभ्यते तादृशः विषयः अपि तत्र दत्तः सन्ति। ग्राफ्टिंग इति शब्दः न स्यात्, प्रक्रिया तु अस्ति। अतः तादृशान् अंशान् अहं यत्र यत्र शक्यं तत्र तत्र अवश्यं वदामि। जनानां तत्र आश्चर्यं भवति, श्रद्धा अपि वर्धते। सत्यं। तत्र सम्भाषणसन्देशपत्रिकायाः तत्र सह सम्पादकत्वमपि भवान् बिभर्ति। अहं ज्ञातुकामः यत् एतस्य नाम सम्भाषणपत्रिकायाः तत्र एतस्याः पत्रिकायाः किमस्ति ऐतिह्यम् अथ पत्रपत्रिकानां, विशेषतः संस्कृतपत्रपत्रिकाणां तत्र ऐतिह्यविषये भवान् संक्षिप्य यदि वदेत्, अथ सम्भाषणपत्रिकायाः वैशिष्ट्यमपि तत्र। 80-81 इति चिन्तयतु। 1981तमे वर्षे संस्कृतस्य आन्दोलनम् आरब्धम्। वस्तुतः तस्य आन्दोलनस्य मूलं पत्रिकायाः चिन्तनम् आसीत् इति इतिहासरचयितारः ज्येष्ठाः वदन्ति। काचित् पत्रिका करणीया, यस्याः पत्रिकायाः आधारेण समाजे सर्वत्रापि संस्कृतं गच्छेत् इति। किन्तु पठितारः के इति प्रश्नः आसीत्। यतोहि सामान्यः जनाः संस्कृतं न जानाति स्म। विद्वांसः ये जानन्ति ते तेषां भाषाम् अन्ये अवगन्तुं न शक्नुवन्ति स्म कठिनत्वात्। अतः सरलेन संस्कृतेन काचित् पत्रिका करणीया इति चिन्तितम् आसीत्। किन्तु तदानीन्तनकाले आदौ भाषायाः प्रचारः भवतु, पठितॄणां निर्माणं भवतु, अनन्तरं पत्रिकायाः आरम्भः भवतु इति ज्येष्ठाः समाजचिन्तकाः सूचितवन्तः। अतः प्रायः 13 वर्षाणि चिन्तनस्य आरम्भानन्तरं पत्रिकया स्वीकृता। 81तमे सामान्यतया वर्षे चिन्तनस्य आरम्भः जातः स्यात्। सेप्टेम्बर् मासे 94तमे वर्षे पत्रिकायाः आरम्भः जातः। तन्नाम गतमासद्वयात् पूर्वम् एषा पत्रिका 30 वर्षीया जाता अस्ति। अतः सरलेन संस्कृतेन गृहस्य अथवा समाजस्य सर्ववयोमतां जनानां पठनयोग्यता यथा स्यात् तथा पत्रिका एषा तदा आरब्धा। इदानीमपि अत्यन्तम् आनन्देन सन्तोषेण च वक्तुं शक्नुमः, गतेषु 30 वर्षेषु एकमपि अपवादं विना निरन्तरं प्रतिमासम् एषा पत्रिका प्रकाशिता अस्ति, प्रकाश्यमाना अस्ति। अपूर्णा अङ्कः अथवा संयुक्ताङ्कः अपि एतस्याः पत्रिकायाः कदापि न आसीत्। समग्र अङ्कः सर्वदापि प्रकाशितः इति स्वाभिमानम् उद्घोषयितुम् इच्छामः। महोदय, वस्तुतः सम्भाषणपत्रिकायां तत्र बहवः विषयाः तत्र नाम गृहीताः भवन्ति। नाम वार्तादिकं वा भवेत् अथवा तत्र उपन्यासादिकं, लेखादिकं, बन्धादिकं वा। अहं ज्ञातुकामः यत् वस्तुतः भारतीयज्ञानपरम्परायाः अपि तत्र विषयाः तत्र अन्तर्मुखिनः भवन्ति वा तत्र, यतोहि भवादृशः तत्र सह सम्पादकः अपि। मादृशः इति कारणेन केवलं न, किन्तु बहवः सन्ति लेखकगणे विद्यमानाः ये विभिन्न विषयान् आश्रित्य लेखान् लिखन्ति। उदाहरणार्थं ज्योतिषमस्ति, मन्दिररचना अस्ति, भूगोलमस्ति, गणितमस्ति,
वनस्पतिशास्त्रविषये तु यत्र यत्र शक्यम् अहम् अपि लिखामि, अन्येपि लिखन्ति। जीवशास्त्रम् इति अस्ति, जेनेटिक्स् इति विषयस्य केचन अंशाः तत्र स्वीकृताः सन्ति। भारतीयवैद्यकीयशास्त्रमस्ति, अथवा जीवनावश्यकविज्ञानम् इति यद् वदन्ति, लैफ् सैन्स्, तद्विषये मम ज्ञानानुसारं मध्ये अस्माभिः किञ्चन सङ्कलनमपि कृतं। पाषाणस्य उपयोगेन दुग्धतः दधिनिर्माणम् इति आधुनिकविषयोपि, आधुनिक नाम इदमिदानीं प्रसिद्धिं गतः विषयः तत्र अस्ति। पुनः विभिन्नाः आकाशगङ्गाः कथं सन्ति, तेषां रचना कथं भवति इत्यादि विषयाः अपि तत्र स्वीकृताः सन्ति। बहवः लेखाः तदा तदा प्रकाश्यन्ते सन्ति। बहुशः धन्यवादाः महोदय, अत्र भवन्तं तत्र धन्यवादान् विज्ञापयामि। नमो नमः। सम्यक्, सर्वतः संस्कृतेन साधितः विज्ञानादि विषय प्रबोधकः च संवादः एषः। अथ संवादाङ्कनप्रसारणात् पश्चात् सम्प्रति क्रमः अधुना गीतसङ्गीतप्रस्तुतेः। यदर्थं प्रकल्पितः अस्ति अस्माभिः भवतां समेषां चिरपरिचितप्रायः संस्कृतसङ्गीतनिर्झरीरूपः क्रमः। श्रुतिः प्रमाणं स्मृतयः प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः सतीर्थराजो जयति प्रयागः। राजो जयति प्रयागः सतीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते यो चित्तः प्रददाति चक्रमा यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः सतीर्थराजो जयति प्रयागः। संस्कृत संभृतं संगीत समन्वितं च उपस्थापनमेतत् नूनं सुमधुरम्। दर्शकाः, अधुना यथाक्रमम् उपस्थापनाक्रमे अवसानं समायातम्। भवतु, अग्रिमे सप्ताहे बहु किमपि अभिनवम् उपस्थापयितुम् इतः एव भवेम सन्नद्धाः वयम्। तर्हि दर्शकाः, एतस्य अङ्कस्य समापनाय अस्मान् आदिशन्तु। तावत् संस्कृतम् इतोपि साग्रहं जानन्तु भवन्तः इति विभावयन्तः स्तुमः नुमश्च सर्वान्। चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमा यः कल्पितार्थांश्च